सूर्यमण्डलाष्टकं सम्पूर्णम् जब प्रसूति स्थिति नाश हेतवे त्रिमयाय त्रिगुणात्मधारिणे विरनिंचे नारायण शंकरात्मने यन्मण्डलं दीप्तिकरं विशालम् रत्नप्रभं तीव्रमनादिरूपम् दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदम् तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं ज्ञानफलं वगम्यं त्रैलोक्यपूज्यं परमं पवित्रम् भक्तिप्रदं भुक्तिमुक्तिप्रदं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं व्याधिविनाशदक्षम् यदृग्यजुस्सामसु सम्प्रगीतम् प्रकाशितं येन भुवनत्रयं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घा यं योगिनो योगजुषा च गम्यं पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वजनेषु पूज्यम् ज्योतिस्वरूपं परमं महान्तम् यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भम् यस्मिन् जगत्सर्वमिदं प्रतिष्ठं पुनातु मां तत्सवितुर्वरेण्यम् फलश्रुति सूर्यमण्डलमष्टकं पुण्यम् यः पठेत् प्रयतः शुचिः सर्वपापविनिर्मुक्तः सूर्यलोके महीयते आयुरारोग्यमैश्वर्यम् पुत्रपौत्रप्रवर्धनम् तेजकीर्तिं बलं विद्या लभते नात्र संशयः इति श्री सूर्यमण्डलाष्टकं सम्पूर्णम् ॐ सूर्याय नमः ॐ भास्कराय नमः ॐ आदित्याय नमः सूर्यदेव भगवान की जय। ॐ शान्ति शान्ति शान्तिः सूर्यमण्डलाष्टकं सम्पूर्णम् ॐ सूर्याय नमः ॐ भास्कराय नमः